लृट् लकारः फ्यूचर् टेन्स्। भविष्यकालार्थे एव लृट् लकारः प्रयुज्यते। प्रत्येकं लकारे त्रयः पुरुषाः त्रीणि वचनानि च भवन्ति। प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः च। एकवचनं, द्विवचनं, बहुवचनं च। लृट् लकारे प्रयुज्यमानाः प्रत्ययाः। प्रथमपुरुषः श्यति, श्यतः, श्यन्ति। मध्यमपुरुषः श्यसि, श्यधः, श्यध। उत्तमपुरुषः श्यामि, श्यावः, श्यामः। पठ् धातुः। प्रथमपुरुषः पठिष्यति, पठिष्यतः, पठिष्यन्ति। मध्यमपुरुषः पठिष्यसि, पठिष्यथः, पठिष्यथ। उत्तमपुरुषः पठिष्यामि, पठिष्यावः, पठिष्यामः। अर्थं पश्यामः। प्रथमपुरुषः पठिष्यति विल् स्टडि, पठिष्यतः टु विल् स्टडि, पठिष्यन्ति मेनि विल् स्टडि। मध्यमपुरुषः पठिष्यसि यु विल् स्टडि, पठिष्यथः यु बोत् विल् स्टडि, पठिष्यथ यु विल् स्टडि। उत्तमपुरुषः पठिष्यामि ऐ विल् स्टडि, पठिष्यावः वि बोत् विल् स्टडि, पठिष्यामः वि विल् स्टडि। गम् धातुः। प्रथमपुरुषः गमिष्यति, गमिष्यतः, गमिष्यन्ति। मध्यमपुरुषः गमिष्यसि, गमिष्यथः, गमिष्यथ। उत्तमपुरुषः गमिष्यामि, गमिष्यावः, गमिष्यामः। अर्थं पश्यामः। प्रथमपुरुषः गमिष्यति विल् गो, गमिष्यतः टु विल् गो, गमिष्यन्ति मेनि विल् गो। मध्यमपुरुषः गमिष्यसि यु विल् गो, गमिष्यथः यु बोत् विल् गो, गमिष्यथ यु विल् गो। उत्तमपुरुषः गमिष्यामि ऐ विल् गो, गमिष्यावः वि बोत् विल् गो, गमिष्यामः वि विल् गो। लिघ् धातुः। प्रथमपुरुषः लेखिष्यति, लेखिष्यतः, लेखिष्यन्ति। मध्यमपुरुषः लेखिष्यसि, लेखिष्यथः, लेखिष्यथ। उत्तमपुरुषः लेखिष्यामि, लेखिष्यावः, लेखिष्यामः। अर्थं पश्यामः। प्रथमपुरुषः लेखिष्यति विल् रैट्, लेखिष्यतः टु विल् रैट्, लेखिष्यन्ति मेनि विल् रैट्। मध्यमपुरुषः लेखिष्यसि यु विल् रैट्, लेखिष्यथः यु बोत् विल् रैट्, लेखिष्यथ यु विल् रैट्। उत्तमपुरुषः लेखिष्यामि ऐ विल् रैट्, लेखिष्यावः वि बोत् विल् रैट्, लेखिष्यामः वि विल् रैट्। कृ धातुः।
प्रथमपुरुषः करिष्यति करिष्यतः करिष्यन्ति। मध्यमपुरुषः करिष्यसि करिष्यथः करिष्यथा। उत्तमपुरुषः करिष्यामि करिष्यावः करिष्यामः। अर्थं पश्यामः। प्रथमपुरुषः करिष्यति विल् डु, करिष्यतः टु विल् डु, करिष्यन्ति मेनि विल् डु। मध्यमपुरुषः करिष्यसि यु विल् डु, करिष्यथः यु बोत् विल् डु, करिष्यथ यु विल् डु। उत्तमपुरुषः करिष्यामि ऐ विल् डु, करिष्यावः वि बोत् विल् डु, करिष्यामः वि विल् डु।